भुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रीमद्वेदान्तदेशिक विरचित गीता भाष्य तात्पर्य चंद्रिकायां द्वितीयाध्यायः तत्र क्रमप्राप्त चतुर्थ पंचम श्लोकौ न षष्ठ सप्तम श्लोकौ वा न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषावः देवस्थिताः प्रमुखे धार्तराष्ट्राः। तद्वा न चतुर्थ पंचम श्लोकयोः एव भाष्यम् आलोकनीयं। भाष्यं पठितमासीत् केवलम्। अथ भगवदुक्त युद्धारंभस्य परंपरया परमनिश्रेयसहेतुत्वरूप हिततमत्व अज्ञानात् तत्प्रतिक्षेपरूपस्य अर्जुनवाक्यस्य उत्थापनम्। भगवान् युद्धं कुरुष्व इत्येवं रूपेण आदेशमकरोत्, परन्तु तस्य आदेशस्य अनुसरणं कर्तुम् इदानीं एषः सिद्धः नास्ति। कुतः? इदं भगवता आदिश्यमानं युद्धं परमनिश्रेयस साधनं मत्कृते हिततमम् इति सः अर्जुनः न ज्ञातवान्। इदं मत्कृते हिततमम् इदं परमनिश्रेयसस्य कृते हेतुभूतम् इति ज्ञानं तत्कृते नास्ति। अतः अज्ञानादेव पुनरपि एतद् युद्धस्य प्रतिक्षेपं करोति। हे गोविन्द, अहं न योत्स्ये। भवान् तु मां युद्धे प्रेरयति, परन्तु अस्मिन् युद्धे संख्ये भीष्मं पितामहं मम आचार्यं द्रोणं वा कथं हनिष्यामि, कथं प्रतियोत्स्यामि? हननं तु भवतु कामं, प्रतियुद्धं प्रतिबाणप्रयोगः एव मत्तः न भवितुमर्हति। यतोहि पुरस्तात् केवलं मदनुजाग्रजाः ये परं वर्तन्ते ते एव न। पितामहोऽस्ति, द्रोणाचार्यो वर्तते। अतः प्रतियोत्स्यामि न प्रतियोत्स्यामि इति तत् प्रतिक्षेपरूपस्य अर्जुनवाक्यस्य उत्थानम्। इषुभिः कथं प्रतियोत्स्यामि हे अरिसूदन? इमौ द्वावपि पूजार्हौ। यस्य
अर्घ्यपाद्यादिना पूजा कार्या तस्य वधार्थम् उद्यमः कथं शक्यः, प्रतियुद्धं कथं शक्यं, कथं शक्यम् इति प्रश्नं कृत्वा त्वमेव वद इति पुनः अपि प्रतिक्षेप पुरस्सरं पृच्छां करोति। तथाविध अज्ञानस्य, एतादृशम् अज्ञानं तत्कृते कारणं तु अस्थाने स्नेहः। अस्थानस्नेहाद्याकुलता मूलम्। अस्थाने स्नेहः व्यपदेशमात्रं बन्धुत्वेन रूपेण विद्यमानेषु एतेषु कौरवेषु स्नेहः। स्नेहात् आकुलता, यत्र स्नेहः आयाति तत्र आकुलता जागर्ति एव। कथमेतेषां हननं कुर्याम् इति स्नेहात् आकुलता मूलत्वं वदन् उत्तरमवापयति, उत्तरमवतारयति। पुनरपि इति उत्तरस्य कृते अवतरणं करोति। पुनरपि पार्थः स्नेहकारुण्य धर्माधर्म भयाकुलः भगवदुक्तं हिततमम् अजानन्निदमुवाच। पार्थः पुनरपि उवाच, अजानन्नुवाच। परमपुरुषेण उक्तं यद्वचनं वर्तते तत् हिततमम् इति अजानन्नुवाच। हिततममिति ज्ञातं भवति चेत् गुरुवाक्यम्, आचार्यवाक्यं, भगवद्वाक्यं, श्रीकृष्णस्य वाक्यं, मित्रतमरूपेण विद्यमानस्य तस्य वाक्यमिति सः युद्धे प्रवृत्तः भवेत्। किं वा भवतु, कृष्णेन उक्तम् अतः करोमि। परन्तु इदानीम् एवं नास्ति। हिततमत्वज्ञानं तत्कृते नाभूत्, अतः प्रतिक्षिपति। अजानन् एव इदम् उवाच। भीष्मद्रोणादिकान् गुरून् बहुमन्तव्यान् कथं हनिष्यामि। यद्यपि परमपुरुषः श्रीकृष्णः युद्धाय उत्तिष्ठ इत्येवं रूपेण तु प्रेरणाम् अयच्छत्, एते केवलं बन्धवः नाममात्रम् इत्यपि अकथयत्। तथापि एतस्य मनसि पूर्णविश्वासः नागतः। अतः पृच्छति, उक्तार्थविषयतया पुनरपि इदमुवाच। पूर्वमेव उक्तत्वात् तेन प्रश्नः कृतः आसीत्, तत्कृतम् उत्तरमपि आगतमासीत्। अतः पुनरपि उवाच। कथम् इत्यादि श्लोके कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। इत्यादि श्लोके द्रोणं च मधुसूदन, द्रोणं च चकारस्य अनुक्त समुच्चयार्थत्व प्रदर्शनाय आदिशब्दः। चकारेण अनुक्ताः अपि अन्ये सर्वेपि तेन अन्विताः। केवलं भीष्मः द्रोणः इति न, अन्येपि सर्वे ज्येष्ठाः ये ये परं द्रुपदः, द्रौपदेयाः, श्वशुरः, मातुलः ये ये वर्तन्ते ते सर्वेपि अत्र ग्राह्याः। अतः चकारः च आदिशब्देन समानः।
द्रोणम् इत्यादि इत्यर्थः। उपात्तस्य अनुपात्तोपलक्षणतया वा उपात्तः भीष्मः द्रोणः तेनैव अन्येषामपि उपलक्षणविधया ग्रहणम्। अतः चकारेण उपलक्षणविधया ग्रहणम् अन्येषामपि भवति इत्यर्थः। केवलं भीष्मं द्रोणमिति न, भीष्मं द्रोणं द्रुपदं मातुलं पितरं पितामहं सम्बन्धिनं श्यालं सर्वं कथं प्रतियोत्स्यामि? एकैकोऽपि सम्बन्धः अत्यन्तं घनिष्ठः अतिसमीपस्थः। अतः प्रतियुद्धं सर्वैः सह शक्यमेव नास्ति। कदाचित् सः दुर्योधनः अपराधं कृतवान्, कदाचित् सः कौरवाणां मध्ये द्वित्राः पूर्णरूपेण स्पष्टरूपेण दुःशासनप्रभृतयः दौष्ट्याचरणम् अकुर्वन्। सर्वे तु सम्पूर्णं न जानन्त्यपि। यत् युधिष्ठिरः वदति, यच्च दुःशासनः वदति, यच्च सः अन्यः निगदति तदेव ते कुर्वन्ति। कदाचित् अज्ञानेनापि स्यात्, परन्तु सर्वेपि तदीयवचो विलासं विश्वासरूपेण उपादाय युद्धार्थमागताः। परन्तु एतेषां सर्वेषां प्रतियुद्धं कथं वा शक्यम्? यथा पृच्छति उपात्तस्य अनुपात्त उपलक्षणतया वा तत्र चकारेण अन्येषां ग्रहणम्। अग्रे पूजार्हावरिसूदना इति वक्ति खलु। पूजार्हाः इमे, पूजार्हाणां वधन्तु सर्वथा शक्यं नास्ति। एतदपेक्षया वरं गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके। गुरूणां हननम् अकृत्वा अथवा प्रतियुद्धं कृत्वा प्रतियुद्धकरणापेक्षया तूष्णीं वीथ्यादिषु अटन् भिक्षाचर्यं कृत्वा जीवनं यापयामि तदेव श्रेयः खलु इति वक्ष्यति वाक्यम्। अतः तदाधारेण इदानीमेव पूजार्हत्वं प्रोक्तम्। पूजार्हशब्दविवक्षितबहुमन्तव्यत्व हेतुतया श्लोकस्थम् अत्र आकृष्य उक्तम्। अग्रे वक्ष्यति तदपि आकृष्य अत्र पूजार्हत्वं प्रोक्तम्। पूजार्हाः गुरवः, गुरुः इति चेत् ज्ञानी, अनुभवी, अधिकज्ञानवान्, बहुमन्तव्यः, विद्वान् इत्यर्थः। अत एव खलु ज्येष्ठेषु श्रेष्ठेषु च वयं नमस्कारादिद्वारा गौरवार्पणं कुर्मः। अतः बहुमन्तव्याः इमे।
द्रोणादिकान् बहुमन्तव्यान् कथं हनिष्यामि। गुरुत्वात् गुरुरूपेण विद्यमानत्वात् तेषां हननं कथं करिष्यामि। द्रोणोऽपि गुरुः, भीष्मोऽपि एकरीत्या गुरुः, बहुमन्तव्यः खलु, अनुभवी। कौरवपाण्डवानां मध्ये अत्यन्तम् अनुभवशाली इति चेत् सः भीष्मः एव। अतः सः ज्येष्ठः, अतः श्रेष्ठः, अतः कुरुवृद्धः, अतः सः एतस्मिन् कुले पितामहरूपेण विद्यमानः। अतः गुरून् इति अग्रे उक्तं यद् वर्तते तत् आकृष्य अत्र पूजार्हौ इत्युक्तम्। इमौ द्वौ, द्रोणः एवञ्च भीष्मः। अन्येष्वपि द्रुपदप्रभृतिषु अनेकेषु पूजार्हत्वं वर्तते, ज्येष्ठत्वं वर्तते, श्रेष्ठत्वं वर्तते, अनुभवशीलत्वं वर्तते। बहुमन्तव्यानिति महानुभावान् इति उत्तरश्लोकस्थ अनुसन्धानाद्वा गुरून् हत्वानि महानुभावान् इति महानुभावाः, अनुभवः अस्मिन् वर्तते इति, महत् महान् अनुभवः अस्मिन् वर्तते, अतः अयं महानुभावः। ज्ञानापेक्षया अनुभवः इतोपि अतिशायितं स्थानं प्राप्नोति। शास्त्रे मया पठितम् अत्र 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 चरित्रेषु आलोकितम् इति वदति चेत् तदानीं सः अनुभवः। चरित्रेषु आलोकितः साक्षात् मत्सम्मुखे एव एवं रूपेण अभूत् इति दर्शयति चेत् तत् सः साक्षात् प्रस्तुतः अनुभवः भवति। अनुभवस्य प्रस्तुतिः भवति चेत् तदानीं सर्वेपि नतमस्तकाः भवन्ति। अतः एते महानुभावाः, महान् अनुभवः येषु वर्तते ते महानुभावाः एते भीष्मद्रोणादयः। अतः बहुमन्तव्यः। आचार्याः एकैकं शब्दमपि सम्यक् आलोच्य तत्रत्य गीतावचनस्य आधारेणैव उपपादयन्तो वर्तन्ते इति श्रीमद्वेदान्तदेशिकाः दर्शयन्तः सन्तः अस्मत्कृते बोधयन्ति। ते स्वत एव बहुमन्तव्या। पश्यन्तु, महानुभावान् इत्युत्तरश्लोकस्थ अनुसन्धानाद्वा ते स्वत एव बहुमन्तव्याः। भीष्मद्रोणादयः महानुभवशालिनः, अनुभवशालिनः। पितामहत्व धनुर्वेदाचार्यत्वादिभिः इति अत्यन्तबहुमन्तव्याः। पितामहः अयम्, अतः अत्यन्त अनुभवी। धनुर्वेदवित्, वेदस्य आचार्यः, आचार्यः एव खलु शिक्षयितुं समर्थः। अतः धनुर्विद्यायामपि एषः अर्जुनाद्यपेक्षयापि परमनिपुणः। अतएव आचार्यः। अतः एते अस्मदपेक्षया बहुमन्तव्याः इति अर्जुनः वदति। अतः पूज्याः
अर्घ्य गंध पुष्प धूपादिभिः पूजार्थम् अर्हाः इमे पितामह प्रभृतयः। पुष्पादिभिः पूजार्हाणां पूजा अनिवृत्तिरेव साहसं हननं तु अतिसाहसम्। पूजामेव न कुर्मः चेत् तदेव साहसं, हननार्थं प्रवृत्तिः प्रतियुद्धमिर्चेत् तद् अतिसाहसं खलु। गुरुभक्त्या च तद्विरोधिभिः सह योद्धव्यम्। गुरुषु भक्तिः श्रद्धा भवेत्, ततः गुरुविरुद्धे ये वर्तन्ते तैः सह योद्धव्यम्। इदानीं गुरुभिः सह एव युद्धं कुर्मः, तत् कथं शक्यम्? न पुनर्गुरुभिः इति कथं गुरून् इषुभिः प्रतियोत्स्यामि इत्यस्य भावः। कथम् अहं हनिष्यामि? अहं शब्देन प्रख्यातवंशत्वादिकम् अभिप्रेतम्। अहं तावान् अर्जुनः पाण्डवः इषुभिः प्रतियोत्स्यामि इत्यस्य हननपर्यन्त प्रतियुद्धाभिप्रायत्वम् उत्तरश्लोकेन विवृतमिति हनिष्यामि इत्युक्तम्। प्रतियोत्स्यामि इति श्लोके प्रोक्तम्, परन्तु कथम् अहं हनिष्यामि इति भाष्यकारैः कथं प्रोक्तं? प्रतियुद्धमेव खलु वक्तव्यम् इति चेत् अग्रे गुरून् आहत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि इह लोके इत्युक्तवान् अर्जुनः। नाम गुरूणां हननं विना भैक्ष्यं योग्यं। तर्हि हननं विना इति हनन अभाव प्रतिपादन मुखेन हननं तु प्रोक्तम्। अतः अत्रापि कथं हनिष्यामि इत्येव अभिप्रायः दर्शितः। कथं प्रतियोत्स्यामि चेत् प्रतियुद्धं कृत्वा प्रतियुद्धस्य फलं किं? हननमेव। अतः कथं हनिष्यामि? अत एव पूजायां पुष्पादिभिः पूजा अकरणमेव साहसं, हननं तु अतिसाहसम् इत्यभिप्रायः। मधुसूदन अरिसूदन शब्दाभ्यां न हि त्वमपि सान्दीपिन्यादिसूदनः इति सूचितम्। मधुसूदन अरिसूदनः, हे मधुसूदन, हे अरिसूदन। नाम अरि शत्रवः, शत्रूणां सूदनं प्रतियोद्धं कर्तुं समर्थः। मधुकैटभराक्षसः तस्य हननार्थं प्रवृत्तः। कथं प्रवृत्तः? अभ्यासं कृत्वैव। अभ्यासः कुत्र कृतः? सान्दीपिनी गुरुकुले। अतः गुरोः स्थानं किमिति भवानपि जानात्येव। यतोहि गुरुकुले एव तवापि अध्ययनम् अभूत्। अहं द्रोणाचार्यस्य गुरुकुले अधीतवान्, त्वं तु सान्दीपिनी गुरोः कुले अध्ययनम् अकरोत्। अतः गुरोः स्थानं कीदृशमिति यावदहं जानामि तदपेक्षया 10 गुणितं 100 गुणितं त्वं तु जानास्येव। अतः अरिसूदन मधुसूदन शब्दादिना सान्दीपिनी गुरुकुलस्य संस्पर्शः सम्बन्धः अनेन ज्ञेयः इति दर्शयन्ति। सान्दीपिन्यादिसूदनः इत्यपि सूचितम्। भोक्तुं चर्तुं
भैक्षं चर्तुम् इह लोके गुरोः द्रोणाचार्यस्य पितामहस्य प्रतियुद्धं कृत्वा हननापेक्षया इदं युद्धं परित्यज्य पूर्णरूपेण वीथ्यादिषु भिक्षाचर्यं कृत्वा जीवनं करिष्यामि तदेव वरं गुरुहननापेक्षया भिक्षाचरणमेव वरं खलु यद्यपि अहं क्षत्रियः यद्यपि मदीयं कर्तव्यं शत्रुहननादिकं यद्यपि राष्ट्रसंरक्षणं मदीयं कर्तव्यं परन्तु प्रतियुद्धस्थाने वर्तन्ते गुरवः ये परं ज्ञानोपदेशमकुर्वन् तत्तादृशाः यस्य परस्तात् धनुर्विद्याम् अहं स्वीकृत्य इदानीम् एतादृशस्थाने अस्मि स एव प्रतियुद्धस्थाने योद्धरूपेण वर्तते तर्हि तदुपरि अहम् इषुप्रयोगं बाणप्रयोगं कथं वा करिष्यामि कथं भीष्ममहं संख्ये द्रोणं च अतः भैक्ष्यमेव चर्तुं योग्यं चर्तुमित्यर्थः भावमात्रार्थस्तु मुन् चर्तुं भैक्ष्यं चर्तुं भैक्ष्यं कर्तुम् इत्यर्थः न तु क्रियार्थोपपदकः तत्र भिक्षाचरणं कर्तुम् इत्येवं रूपेण अर्थः नास्ति भैक्षं चर्तुं भैक्षं कर्तुम् इति भावः कारणं किमिति चेत् शरीरमिदं प्राप्तं प्राप्तेन शरीरेण जीवनं तु कर्तव्यं जीवनं यापयितव्यं युद्धं कृत्वापि जीवनयापनं शक्यं केवलं तूष्णीं स्थित्वा भिक्षाचरणादिना अन्नपानादिकं प्राप्य जीवनं कर्तुं किं न शक्यते अतः या काचित् उपजीविका जीवनार्थम् आश्रयणीया इदानीम् उपजीविका भिक्षाचरणरूप उपजीविका एव आश्रीयते युद्धमेव आश्रयणीयमिति किं नियमः यद्यपि नियमः तथापि प्रतियुद्धे आचार्यः अस्ति गुरुः अस्ति प्रतियोद्धरूपेण अतः या काचित् जीविका आश्रयणीया तथापि गुरुवद लब्ध भोगेभ्यः यह लोके परधर्मरूप भैक्षाचरणमपि श्रेयः गुरुवधं कृत्वा सुखानुभवः कर्तव्यः खलु तदपेक्षया अन्यस्य धर्मः अयं भिक्षुकस्य धर्मः भिक्षाचरणम् अन्यधर्मस्य आश्रयणमपि एतदपेक्षया वरं श्रेष्ठमेव अतः भिक्षाचरणं युद्धापेक्षया प्रशस्यतरम् इति मनसि विभाव्य श्रेयो भोक्तुं भैक्ष्यमपीह लोके इति वक्ति अर्जुन महाप्रभाव गुरुवध महाप्रभाव गुरुवध साध्य पारलौकिक दुःखस्य अतिमहत्वात् इति भावः अयं गुरुः सामान्यः गुरुः नास्ति महाप्रभावयुक्तः गुरुः अयं पाण्डवानां कौरवाणां सर्वेषाञ्च अयं गुरुः महाप्रभावयुक्तः गुरुः
तस्य गुरोः वधः तद्वधेन किं लभ्यते इति चेत् परलोके सुखं न लभ्यते, अपि तु महद्दुःखप्राप्तिः एव। पारलौकिकस्य दुःखस्य अतिमहत्वात् तद् मास्तु, भिक्षाचरणमेव अस्तु। यद्यपि भिक्षाचरणं भिक्षुकस्य धर्मः, मम धर्मः नास्ति, यतोहि अहं क्षत्रियः, मम धर्मः युद्धं। परन्तु युद्धात् प्राप्यमाण लोकः दुःखलोकः तदपेक्ष गौरवादिनरकप्राप्तिः गुरुहननेन। ब्रह्महत्यादोषः यावत् बलवान् यावान् बलवान् तदपेक्षया दशगुणितोत्तरक्रमेण बलवान् अयं दोषः। अतः रौरवादिनरकप्राप्तिरेव भवति। अतः तदपेक्षया वरं भिक्षाचरणम्, अन्यधर्माश्रयणम्। प्रकृतविरुद्धार्थत्वभ्रमव्युदासाय पूर्वश्लोकस्थ कथं शब्दानुषङ्गात् अतिनृशंसत्वसामर्थ्यात् तुशब्दद्योतितवैषम्याच्च कथं तरामित्युक्तम्। कथम् इत्युक्तं तत्र अत्र तु एते आचार्याः कथं तराम् इति अग्रे भुञ्जीय भोगान् रुधिरप्रधिग्धान् इति दर्शयति। कथं तराम् अहं रुधिरप्रधिग्धान् एतान् भोगान् भुञ्जीया, कथं भुञ्जीया इत्येवं रूपेण पृच्छति। पूर्वं तुशब्देन प्रोक्तः, श्लोके एव कथं शब्दः अपि अस्ति। तदनुषङ्गात् अत्र एतत् कार्यम् अतिनृशंसं परमतुच्छम् इत्यर्थः। यद्यपि गुरुभिः सह युद्धकरणं तुच्छम्, इदानीं गुरुभिः सह युद्धमेव न, गुरूणां हननपर्यन्तं गन्तव्यम्। एतद् गुरोः हननपर्यन्तगतिः या वर्तते तत् अतिनृशंसं कार्यम्, सर्वथा निकृष्टं कर्म। एतदपेक्षया निकृष्टं कर्म लोके अन्यत् किमपि नास्त्येव। अतः आचार्याणां वधादिना समुत्पन्न रक्तस्रावेण स्निग्धम् इदं सिंहासनादि सुखम् इंद्रप्रस्थादि सुखम् कथमहं भुञ्जीय। दर्शयति अतिनृशंसत्वसामर्थ्यात् तुशब्दद्योतितवैषम्याच्च हत्वार्थकामावस्तु गुरून् इहैव। रुधिरप्रदिग्धान् भोगान् कथं भुञ्जीय, कथं तरामित्येवं रूपेण आचार्यः कथमित्यस्य कथं तरामित्येवं रूपेण अत्र इतोप्यधिकम् एतत् सुखभोगादिकं तु सर्वथा शक्यं नास्ति। एतेषां हननमेव शक्यं नास्ति। हननलब्धराज्यसुखभोगः तु सर्वथा शक्यो नास्ति। यतोहि अयं राज्यसुखविशेषः बन्धुरक्तसिक्तं गुरुरक्तसिक्तं भवति। अतः अतिनिकृष्टम्। गर्हायां लडति जात्वोः विभाषा कथमिलिञ्च इति अत्र भुञ्जीय, कथं भुञ्जीय लिङ् प्रयोगः।
गर्हार्थे लिङ् प्रयोगः प्रमाणमपि दर्शयन्ति। अर्थकामान् इत्यत्र द्वन्द्वादिभ्रान्तिनिवर्तनाय समास तदंशद्वयार्थः भोगेष्वतिमात्रसक्तान् इत्युक्तः। अर्थकामान् अहं कथं भुञ्जीया इति दर्शयति, कथन्तरां भुञ्जीया इति। एतेषां हनन अनन्तरं प्राप्यमाणः अर्थः कामः इत्यनेन सुखम्, एतद्वयमपि तत्र द्वन्द्वो नास्ति। तदंशद्वयार्थः भोगेष्वतिमात्रसक्तान्, यतोहि भोगः इत्याकारकः एव खलु एतेषां कृते आसक्तिः। केषां कृते? कौरवाणां कृते। अतः भोगेष्वतिमात्रसक्ताः ते, तेषां कृते अर्थः कामः इति एतद् उभयमेव दृश्यमानं भवति, न धर्मः न मोक्षः। ते धर्मं न पश्येयुः, वयं तु धर्मं द्रष्टुं शक्नुमः खलु। ते मोक्षं न पश्येयुः, परन्तु वयं तु मोक्षम् अवगन्तुं शक्नुमः खलु। अतः योऽयम् अर्थः अस्माभिः प्राप्यमाणः भवति, योऽयं कामः सुखम् अस्माभिः एतद् युद्धस्य फलरूपेण प्राप्यमाणं भवति, तत्सर्वं पूर्णरूपेण रुधिरप्रदिग्धं रक्तसिक्तं सिंहासनादिकं नगरादिकं राज्यादिकं राज्यगतवस्त्रादिकं आभरणादिकं निखिलमपि रक्तसिक्तमेव। अतः तत् कथं भुञ्जीय? येषां कृते भोगे अतिमात्रशक्तिः अस्ति, आसक्तिर्वर्तते, ते एव भोक्तुं शक्नुयुः। एतेषां भोगे अतिमात्रशक्तिः अस्ति दुर्योधनप्रभृतीनां कृते, अतः ते भुञ्जन्तु काम। अतः तेषां कृते एव इदं निखिलमपि सुखादिकम् अर्थकामादिकं परित्यजामः। वस्तुतः कामे सुखे एव आसक्तिः, सुखे सुखस्य प्राप्तिः अर्थे न भवति, अतः अर्थेषु आसक्तिः। अर्थेषु कामः येषां ते अर्थकामः इति विग्रहः। अवर्ज्यो हि व्यधिकरणो बहुव्रीहि जन्माद्युत्तरपदः। अर्थेषु कामः येषां ते अर्थ्यन्ते इति अर्थः कामः, कामश्च अतिमात्रसङ्गः वक्ष्यते, तदपि वक्तुं शक्यते। अर्थ्यन्ते इति अर्थाः भोगाः, अर्थशब्देनापि भोगः उच्यते। भोगे कामः इति चेत् भोगे अतिमात्रशक्तिः इत्यर्थः। अर्थकामः शब्देन अर्थेषु कामः इत्यपि वक्तुं शक्यते। अर्थः एव सुखं, साधने साध्योपचारः। तत्र कामः इति चेत् अर्थे कामः नाम अतिमात्रशक्तिः। केचन जनाः धनम् अधिकादधिकम् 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 अर्जनीयम् इत्येवं रूपेण तत्रैव प्रवृत्ताः भवन्ति। सर्वदा धनस्य अर्जने एव प्रवृत्ताः, तस्मात् प्राप्यमाण सुखविषयचिन्तनमपि नास्ति। एवं रूपेण धन अर्जने प्रवृत्ताः भवन्ति, अतिमात्रसक्ताः धनेषु इत्यर्थः।
यद्वा अर्थं कामयन्ते इति अर्थकामाः धनं कामयन्ते इत्यर्थः ते निष्कामाश्चेत् तद्भोगहरणमपि शक्येत। ते निष्कामाश्चेत् तद्भोगहरणमपि शक्येत। इदं तु क्षुधितानाम् ओदनहरणवत् इति भावः। ते निष्कामाश्चेत् तूष्णीं भवेयुः, परन्तु ते तूष्णीं न भवन्ति। अर्थकामः क्षुधिताः। क्षुधितः यथा ओदनस्य हरणं करोति अन्नस्य, कथमपि अन्नं प्राप्नोति, चौर्यं कृत्वा वा अन्नं प्राप्नोति। श्रुतिरपि वक्ति खलु तस्माद्यया कया च विधया बह्वन्नं प्राप्नुयात्। अधिकम् अन्नं यया कया च विधया प्राप्नुयात्। विना अन्नं एषः साधनादिकमपि कर्तुं न शक्नोति खलु। अतः क्षुधिताः यदा ओदनस्य हरणं कुर्वन्ति तथा अर्थेषु अतिमात्रसक्ताः अर्थस्य हरणमेव कुर्वन्ति। यथा इदानीं राजकीयधुरन्धराः सर्वेपि सर्वथा सर्वदा धनस्य हरणं सार्वत्रिकरूपेण कुर्वन्तः एव भवन्ति। हननादप्यतिनृशंसत्वसूचनाय भोगरुधिरादिशब्दैः अर्थसिद्धः तुशब्देन च द्योतितः विशेषः तैः इत्यादिना उक्तः। हननादपि अतिनृशंसम् अर्थकामहरणं हननवधापेक्षयापि अतिनृशंसम्। कुतः इत्येतत् अर्थकामादिकं भोगादिकं निखिलमपि रुधिरप्रदिग्धं रक्तसिक्तम्। अतः एव लोके अन्यस्य कस्यापि धनस्य अधिकारी वयं न भवितुमर्हामः। अस्माभिः अर्जितस्य धनस्यैव वयम् अधिकारिणः। अस्मत्कृते यावदपेक्षितं तावदर्जितस्य धनस्यैव वयम् अधिकारिणः। अस्माभिः सामर्थ्यं वर्तते इति अधिकम् आर्जितं स्यात्, परन्तु तस्य भोगार्थं वयं न अधिकारिणः। यतोहि अस्माकं सामर्थ्यं तत्र नास्ति, अस्मदधिकारः एव तत्र नास्ति। वस्तुस्थितिः अपि एतादृशी एव खलु। यावत् शक्यं तावदेव भोक्तुं शक्यते, अतोप्यधिकं तु सर्वथा न। अतः गुरुवधसाध्य भोगाः रुधिरप्रदिग्ध गुरुस्मृतिहेतुत्वात्। गुरुवधेन प्राप्यमाणः यः भोगः वर्तते तद्भोगः वारं वारं गुरुमेव स्मारयति, पूजार्हमेव स्मारयति, पितामहमेव स्मारयति। अस्माकं पूर्वजानामेव संस्मरणं वारं वारम् अस्मत्कृते यच्छति। अतः तद्भोगं वयं कर्तुं न शक्नुमः। स्वयमपि तथाविधाः इव दुर्भोजाः भवन्ति। रुधिरप्रदिग्ध गुरुस्मृति हेतुत्वात् स्वयमपि तथाविधाः इव दुर्भोजाः भोगार्थं योग्यरूपेण विद्यमानाः न भवामः। अतः ऐहिकलौकिकसुखमपि नास्ति, ऐहिकसुखमपि नास्ति, लौकिकसुखमपि नास्ति। इहलोके विद्यमानं सुखमपि ईषदपि वयं प्राप्तुं न शक्नुमः अनेन विजयेन। रुधिरप्रदिग्धशब्दाभिप्रायः। अतः तद्रुधिरेण उपसिच्य कथं भुञ्जीय। तद्रुधिरेण पितामह आचार्यादिरुधिरेण प्रसिच्य प्रकर्षेण सिच्य सेचनं कृत्वा एतत् सिंहासनादिभोगादिकं राज्यसुखादिकं कथं भुञ्जीय।
इति आचार्याः तद्वचसः स्फुटरूपेण अभिप्रायं दर्शयन्ति। उपसेचनम् उपसिच्य इत्युक्तं चेत् उपसेचनं नाम किं? स्वयम् अद्यमानत्वे सति अन्यस्यापि अदनहेतुः। उपसेचनम् उपुन्काय ऊर्हाय तत् स्वयम् अद्यमानं भवति, अन्यस्यापि दध्यन्नस्य अदनहेतुः अपि भवति। उपसेचनं वर्तते चेत् दध्यन्नं भोक्तुं शक्नुमः, किञ्चित् अधिकं भवति चेत्। अतः स्वयं मद्यमानत्वे सति अन्यस्य अदनहेतुः तत्। एवं रुधिरेण सिक्तं चेदपि तत् सम्मार्ज्य सिंहासनस्य भोगादिकं कर्तुं शक्यते खलु चेत् रुधिरेण प्रदिग्धम्, अतः रुधिरम् उपसेचनरूपेण भवति। अतः तेषां रुधिरमेव अहं पिबामि इत्यर्थः। यथा उपसेचनस्य पानं दध्यन्नेन सह भवति, तथा रुधिरमपि अस्माभिः भुज्यमानमेव भवति। अतः रुधिरस्य उपसेचनेन सह योजनां कृत्वा रुधिरम् उपसिच्य इत्युक्तम्। रुधिरप्रदिग्धान् रुधिर उपसिक्तान् इति व्याख्यानम् आचार्याणाम्। तद्रुधिरमेव भोगसाधनं भवति, कारणं भवति। यथा ऊर्हाय उप्पनकाय उपसेचनम् आचार अन्यस्य अदनहेतुः भवति दध्यन्नादीनां, तथा आचार्याणां रुधिरम् अन्यस्य अदनहेतुत्वेन रूपेण भवति। तत् कथमपि न भवेत् खलु। आचार्यद्रोहः सः, गुरुद्रोहः सः, पितामहद्रोहः सः, महानुभावानाम् अनुभविनां द्रोहः। द्रोहस्य कृते प्रायश्चित्तमेव नास्ति। अतः इहलोकेऽपि सुखं नास्ति, परलोकेऽपि सुखं नास्ति। तादृशं कार्यं किमर्थम् अस्माभिः कर्तव्यं? तदपेक्षया अन्यधर्माश्रयणं कृत्वा, भिक्षुकधर्माश्रयणं कृत्वा, भिक्षां कृत्वा जीवनं कथमपि यापयन्तः सन्तः अग्रे सरामः इति पाण्डवानां सर्वेषामेव अभिप्रायं। स्वयम् अयम् अर्जुनः एकाकी श्रीकृष्णस्य पुरस्तात् उपस्थापयति। इह तु तदुभयमपि विपरीतमिति भावः। राज्यमपि रुधिरमपि उभयमपि विरुद्धम्। अतः सुखं भोगस्य उपसेचनम् उभयमपि विरुद्धम्। अतः अहं कथम् अस्य भोगं करिष्यामि इत्यभिप्रायेण उपपादयति। तदग्रे षष्ठसप्तमश्लोकौ तद् अग्रिमे वर्गे आलोकयामः। न चैतद्विद्मः इति। கேட்குறதா சரியா?